லட்சுமி வெங்கட்ரமண சுவாமி பிரம்மோற்சவம் இன்று 9வது நாள். வசந்த உற்சவம் வெகு சிறப்பாக கொண்டாடினர். சுமார் 100கணக்கான பெண்களும் ஆண்களும் கோயில் அருகாமல் உள்ள குளத்தில் வசந்த உற்சவம் நடத்தி வெகு விமர்சையாக பூஜை புரஸ்காரம் செய்யப்பட்டது. महान्तो न गृह्णन्तो आरम्भ मुहूर्तस्तु सुमुहूर्तो अस्तु। ओम शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव शोभाविद्विषावहै। ओम शान्तिः शान्तिः भृगुर्वै वारुणिः वरुणं विदगमुपससार अधीः भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनो वाचमिति भगवोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ते यत्प्रयन्त्यपि संविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोदप्यत सतपस्तप्यज्ञाय पुनरेव वरुणं पितरमुपससार अदेः भगवो ब्रह्मेति तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति जीवन्ते कालं प्रयन्त्यपि संविशन्ति तद्विज्ञाय पुनरेव पुरणेव विसरम्भुसार अदेः भगवो ब्रह्मेति तगम्होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोदप्यत सतपस्तप्वा नो ब्रह्मेति व्यजानात् मनसोऽप्येव खल्विमानि भूतानि जायन्ते मनस्य स यश्चायं पुरुषे यश्चासावादित्ये स एवः स य एवं विदे एतमन्नमयमात्मानमुपसङ्क्रामते एतं प्राणमयमात्मानमुपसङ्क्रामते एतं मनोमयमयमात्मानमुपसङ्क्रामते एतानन्दमयमात्मानमुपसङ्क्रामते तदप्येन श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न विभेति कुतश्च नेदे एकगुम्भवापनतपति किमहगो साधुना करवो पार्श्वे स्वकर्मणः समवर्तताधे पुरुषस्य विश्वमाजानवग्रे हिरण्यं विन्देयं गावश्वं पुरुषाणः ईश्वरीं सर्वभूतानां कामिहोपक्वजेश्वयं मनसः काममापूतिं वाचः सत्यमशीमहे प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवच्चसेन महान्येभ्य अन्नन्न परिचक्ष नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासेत ब्रह्मवान् भवति तद्ब्रह्मणः परिमल इत्युपासेत नम्यन्ते स्मै कामाः परिहे प्रियाः दातव्याः स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवं विद् अस्माल्लोकान् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्राम्य एकं प्राणमयमात्मानमुपसङ्क्रम्य एकं मनोमयमात्मानमुपसङ्क्रम्य एकं विज्ञानमयमात्मानमुपसङ्क्रम्य एकमानन्दमयमात्मानमुपसङ्क्रम्य नास्ते
प्राकाराम् आर्द्रां ज्वलन्ति तृप्तां तर्पयन्ति భగవంతుని పొగడే కన్నా వాడు భక్తుల్ని పొగిడితే మమ్మల్ని. For your neuro and holistic problems, Dr. J. Mariadas, near Municipal Ground, First Cross Road. 100% pure and clean. No compromise. Best quality. Family restaurant. 100% Ambur and Dindukal style. Biryani. 100% Venus Biryani. Near Government Maternity Hospital, Maharaja Road, Robertsonpet. For all NCERT, CBSE textbooks, guides, PUC, ITI, BE textbooks, guides and classmate notes, and for all the types of stationery available only at Satya Bookstore, opposite to Karur Vaishya ATM, Aladamara, Bemmal Nagar, KGF. For more details, contact 8073962145.